శ్రీ దుర్గాసప్తశతి మూడవ అధ్యాయము. అథ తృతీయోధ్యాయః మధ్యమచరిత్రః. సేనాధిపతులతో పాటుగా మహిషాసురుని వధించుట. ధ్యానం. ఓం ఉద్యద్భానుసహస్రకాంతిమరుణక్షౌమాం శిరోమాలికాం రక్తాలిప్తపయోధరాంజపవటీం విద్యామభైతిం వరం హస్తాబ్జైర్దదతీం త్రినేత్రవిలసద్వక్త్రారవిందశ్రియం దేవీం బద్ధహిమాంశురత్నమకుటాం వందే రవిందస్థితాం. ఓం ఋషిరువాచ నిహన్యమానం తత్సైన్యమవలోక్య మహాసురః సేనానీ చిక్షురః కోపాధ్యయో యోద్ధుమథాంబికాం సదేవీం శరవర్షేణ వవర్ష సమరే సురః యథా మేరుగిరే శృంగన్ తోయవర్షేణ తోయదః. తస్య చిత్వా తతో దేవీ లీలయైవ శరోత్కరాన్ జఘానతురగాన్ బాణైర్యంతారంచైవ వాజినాం చిచ్ఛేద చ ధనుస్సద్యో ధ్వజం చాతి సముచ్ఛ్రితం వివ్యాధ చైవ గాత్రేషు ఛిన్నధన్వా నమాశుగైః సచ్ఛిన్నధన్వా విరథో హతాశ్వో హతసారథిః అభ్యధావత తాన్ దేవీం ఖడ్గచర్మధరోऽసురः సింహమాహత్య ఖడ్గేన తీక్ష్ణధారేణ మూర్ధని ఆజఘాన భుజే సవ్యే దేవీమప్యతివేగవాన్ తస్యాః ఖడ్గో భుజం ప్రాప్య పఫాల నృపనందన తతో జగ్రాహ శూలం స కౌపాదరుణలోచనః జిక్షేప చ తతస్తత్తు భద్రకాళ్యాం మహాసురः జాజ్వల్యమానం తేజోభిः రవిబింబమివాంబరాత్ దృష్ట్వా తదా పతच्छూలం దేవీ శూలమముంచత తच्छూలం శతధా తేన నీతం స చ మహాసురः హతే తస్మిన్ మహావీర్యే మహిషస్య చ మూపతౌ ఆజగామ గజారూఢశ్చామరస్త్రిదశార్దనः సోపి శక్తిం ముమోచాథ దేవ్యాస్తామంబికాధృతం హుంకారాభిహతాం భూమౌ పాతయామాస నిష్ప్రభాం భగ్నాం శక్తిం నిపతితాన్ దృష్ట్వా క్రోధసమన్వితः చిక్షేప చామరశూలం బాణైస్తదపి సాచ్ఛినత్ తతః సింహः సముత్పత్య గజకుంభాంతరే స్థితः బాహుయుద్ధేన యుయుధే తేనోచ్చైస్త్రిదశారిణా యుధ్యమానౌ తతస్తౌ తు తస్మాన్నాగాన్మహీంగతౌ యుయుధానేతి సంరబ్ధౌ ప్రహారైరతిదారుణైః తతో వేగాత్ కముత్పత్య నిపత్య చ మృగారిణా కరప్రహారేణ శిరశ్చామరస్య పృథక్కృతం ఉదగ్రశ్చరణే దేవ్యా శిలావృక్షాదిభిర్హతः దంతముష్టితలైశ్చైవ करालश्च निपातितः देवी क्रुद्धा गदापातैश्चूर्णयामास चोद्दतं वाष्कलं भिन्दिपालेन बाणैस्ताम्रं तथान्धकम् उग्रास्यमुग्रवीर्यं च तथैव च महाहनुं त्रिनेत्रा च त्रिशूलेन जघान परमेश्वरी बिडालस्यासिनाकायात् पातयामास वै शिरः दुर्धरं दुर्मुखं चोभौ शरैर्निन्येयमक्षयम्. एवं सङ्क्षीयमाणे तु स्वसैन्ये महिषासुरः माहिषेण स्वरूपेण त्रासयामास तान् गणान् कांश्चित्तुण्डप्रहारेण कुरक्षेपैस्तथा परान् लाङ्गूलताडितांश्चान्यान् शृङ्गाभ्यां च विदारितान्। वेगेन कांश्चिदपरान्नादेन भ्रमणेन च निःश्वासपवनेनान्यान् पातयामास भूतले। निपात्य प्रमथानीकमभ्यधावत सोऽसुरः सिंहं हन्तुं महादेव्याः कोपं चक्रे ततोऽम्बिका। सोऽपि कोपान्महावीर्यः खुरक्षुण्णमहीतलः शृङ्गाभ्यां पर्वतानुच्चां चिक्षेप च ननाद च। वेगभ्रमणविक्षुण्णा मही तस्य व्यशीर्यत लाङ्गूलेनाहतश्चाब्धिः प्लावयामास सर्वतः। धुतशृङ्गविभिन्नाश्च खण्डं खण्डं ययुर्गणाः श्वासानिलास्थाः शतशो निपेतुर्नभसोऽचलाः। इति क्रोधसमात्माता मापतन्तं महासुरम्। दृष्ट्वा सा चण्डिका कोपं तद्वधाय तदाकरोत्। सा क्षिप्त्वा तस्य वैपाशं तम्बबन्धमहासुरं तत्याजमाहिषं रूपं सोऽपि बद्धो महामृधे। ततः सिंहो भवत्सद्यो यावत्तस्याम्बिका शिरः छिनत्ति तावत्पुरुषः खड्गपाणिरदृश्यत। तत एवाशु पुरुषं देवी चिच्छेदसायकैः तं खड्गचर्मणा सार्धं ततः सोऽभून्महागजः। करेण च महासिंहं तं च कर्ष जगर्ज च। कर्षतस्तु करं देवी खड्गेन निरकृन्तत। ततो महासुरो भूयो माहिषौवपुरास्थितः तथैव क्षोभयामास त्रैलोक्यं सचराचरं। ततः क्रुद्धा जगन्माता चण्डिकापानमुत्तमं पपौ पुनः पुनश्चैव जहासारुणलोचना। ननर्द चासुरः सोऽपि बलवीर्यमदोद्धतः विषाणाभ्यां च चिक्षेप चण्डिकां प्रतिभूधरान्। सा च तान् प्रहितांस्तेन चूर्णयन्ती शरोत्करैः। उवाच तं मदोद्धूता मुखरागाकुलाक्षरम्। देव्युवाच गर्ज गर्ज क्षणं मूढा मधु यावत् पिबाम्यहं मया त्वयि हतेऽत्रैव गर्जिष्यन्त्यासु देवताः। ऋषिरुवाच एवमुक्त्वा समुत्पत्य सारूढातं महासुरं पादेनाक्रम्य कण्ठे च शूलेनैनमताडयत्। ततः सोऽपि पदाक्रान्तस्तया निजमुखात्ततः अर्धनिष्क्रान्त एवासीत् देव्या वीर्येण संवृतः। अर्धनिष्क्रान्त एवासौ युध्यमानो महासुरः तया महासिना देव्या शिरश्छित्त्वा निपातितः। ततो हाहाकृतं सर्वं दैत्यसैन्यन्ननाशतत्। प्रहर्षं च परं जग्मुः सकला देवतागणाः। तुष्टुवुस्तां सुरादेवीं सह दिव्यैर्महर्षिभिः। जगुर्गन्धर्वपतयो ननृताश्चाप्सरोगणाः। ॐ जय जय श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवी माहात्म्ये महिषासुरमोक्षो नाम तृतीयः।